ॐ श्री गायत्री रामायणं तपस्वाध्याय निरतं तपस्वी वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवं साहत्वा राक्षसान् सर्वान् यज्ञघ्नान् रघुनन्दन ऋषिभिः पूजितः सम्यक् यदेन्द्रो विजयी पुरा विश्वामित्रौ सधर्मात्मा श्रुत्वा जनकभाषितं वत्स रामधनु पश्य इति राघवमब्रवीत् तुष्टावास्य तदा वंशं प्रविश्य स विशाम्पते शतनीयं नरेन्द्रस्य तदा साज्यव्यतिष्ठतां वनवासं हि सङ्ख्याय वासां स्याभरणानि च भर्तारमनुगच्छन्त्यै सीतायै स्वसुरो ददौ राजा सत्यं च धर्मं च राजा कुलवतां कुलम् राजा माता पिता चैव राजा हितकरो नृणां निरीक्ष्य स मुहूर्तं तु ददर्श भरतो गुरुम् उटजे राममासीनं जटावल्कलधारिणं यदि बुद्धिः कृता द्रष्टुमगस्त्यन्तं महामुनिम् अद्यैव गमने बुद्धिं रोचयस्व महायशाव भरतस्यार्यपुत्रस्य श्वश्रूणां मम च प्रभो मृगः रूपमिदं व्यक्तं विस्मयं जनयिष्यति गच्छ शीघ्रमितो रामसुग्रीवं च महाबलं वयस्यं त्वं कुरु क्षिप्रमितो गत्वा राघव देशकालौ प्रतीक्षस्व क्षीयमानं प्रिया प्रिये सुखदुःखसह काले सुग्रीववशगो भव वन्द्यास्ते तु तपःसिद्धा तपसा वीतकल्मषा प्रष्टव्यामपि सीताया प्रवृत्तिं विनयान्वितै स निर्जित्य पुरीं लङ्कां श्रेष्ठां तां कामरूपिणीं विक्रमेण महातेजा हनुमान् मारुतात्मजौ धन्या देवा स गन्धर्वा सिद्धाश्च परवर्षयौ मनुवस्यन्ति ये वीरं रामं राजीवलोचनं मङ्गलाभिमुखी तस्य तदा सेन महाकपे उपतस्ते विशालाक्षी प्रयति हव्यवाहनं हितं महार्दं मृदुहेतुसंहितं व्यतीतकालायति सुप्रतीक्षणं निशम्य यद्वाक्यमुपस्थितज्वर प्रसङ्गवानुत्तरमेध च ब्रवीत् धर्मात्मा रक्षसां श्रेष्ठः सम्प्राप्तोऽयं विभीषण लङ्काश्रेयमिदं श्रीमान् ध्रुवं प्राप्नोच्च कण्टकम् यो वज्रपातानलसन्निपाता न चुक्षुभुं नापि चचाल राजा राजा स रामबाणाभिहतो भृशातश्च चालचापञ्च मुमोच वीर यस्य विक्रममासाद्य राक्षसा निधनं गता तं मन्ये राघवं वीरं नारायणमपातकं न ते ददृशिरे रामं
दहन्तमपि वाहिनीं मोहिता परमास्त्रेण गान्धर्वेण महात्मना प्रणम्य दैवतेभ्यश्च ब्राह्मणेभ्यश्च मैथिली बद्धाञ्जलिपुटा चेदमुवाचाग्निसमीपता चलनात् पर्वते इन्द्रस्य गुणादेवाश्च कंपिता चचाल पार्वती चापि तदा सृष्टा महेश्वरं दारः पुत्रः पुरं राष्ट्रं भोगाचादनभाजनं सर्वमेवाविभक्तं नो भविष्यति हरीश्वरा यामेव रात्रिं शत्रुघ्नं पर्णशालां समाविशत् तामेव रात्रिं सीतापि प्रसूता दारकद्वयम् इदं रामायणं कृष्णं गायत्रीबीजसंयुतं त्रिसंज्ञं यः पठेन्नित्यं सर्वपापैः प्रमुच्यते इति गायत्री रामायणम्।